सोमवार का दिन भगवान शिव की आराधना के लिए सर्वोत्तम दिन होता है। सभी देवी देवताओं में सबसे सरल स्वभाव के देवता भोलेनाथ को माना जाता है। पौराणिक कथाओं के अनुसार इस दिन पूजा अर्चना करने से विशेष फल की प्राप्ति होती है और सभी मनोकामनाएं पूर्ण होती हैं। यहाँ हम आपको भगवान शिव का एक ऐसा मंत्र बताने जा रहे हैं जिस मंत्र का श्रवण करने से या इस मंत्र का जाप करने से भगवान शिव अपने भक्तों की सभी मनोकामनाएं पूरी करते हैं। कहते हैं ये मंत्र आपकी मनोकामना भगवान भोलेनाथ तक पहुंचाता है और भगवान भोलेनाथ अपने भक्तों की उन सभी मनोकामनाओं को पूर्ण करते हैं। शिव की महिमा अपरंपार है। शिव ही हैं जो हमें ध्यान और साधना का मार्ग सिखाते हैं। महादेव ने ही इस सृष्टि को मुक्ति का मार्ग का साधन बताया है, जिनका उपयोग करके कोई भी व्यक्ति अपने जीवन में सफल हो सकता है। भगवान शिव सबकी मनोकामनाएं पूर्ण करते हैं। सोमवार के दिन भगवान शिव की पूजा अर्चना करने का विशेष महत्व होता है। तो प्यारे भक्तों, भगवान शिव को प्रसन्न करने और उनकी कृपा पाने के लिए आज हम आपको जो मंत्र बताने वाले हैं वह बहुत ही चमत्कारी मंत्र है। अगर आप इस मंत्र का नियमित रूप से 108 बार जाप या श्रवण कर लेते हैं तो आपको शीघ्र ही लाभ मिलने लग जाएगा। जीवन में उन्नति होनी प्रारंभ हो जाएगी। भगवान शिव तो हमेशा ही ध्यान में रहते हैं, तो उन्हें प्रसन्न करना बहुत ही आसान होता है। सोमवार को भगवान शिव को सिर्फ एक लोटा जल अर्पित कर दिए तो भी वह एक लोटा जल भी विशेष लाभकारी माना जाता है। अगर आप किसी भी बीमारी से परेशान हैं या आपका काम धंधा बिगड़ रहा है, धन की हमेशा ही कमी बनी रहती है, व्यापार में उन्नति ही नहीं हो रही है, घर में हमेशा धन संपदा की कमी बनी रहती है, तो आज से ही इस महामंत्र का जाप या श्रवण करना प्रारंभ कर दें तो जीवन में आपको शुभ परिणाम मिलने लग जाएंगे। महादेव के इस चमत्कारी मंत्र को यदि आप सुन लेते हैं तो आपके जीवन में सुख शांति, सुख समृद्धि का वास होना प्रारंभ हो जाएगा। कहते हैं यह मंत्र इतना चमत्कारी है कि आपकी सभी मनोकामनाओं को महादेव तक पहुंचाता है और महादेव आपकी उन सभी मनोकामनाओं को तुरंत पूर्ण कर देते हैं। आपको यह मंत्र 108 बार सुनना है, आधा अधूरा नहीं सुनना है। इसको दिन या रात में कभी भी आप, जब भी आपके पास समय हो, शांत मन से भगवान शिव का ध्यान करते हुए भगवान महादेव का मनमोहक स्वरूप का ध्यान करते हुए इस मंत्र को सुनना है। दोस्तों, आइए इस महामंत्र को श्रवण करते हैं। देवों के देव महादेव को खुश करना बहुत ही आसान है। उनको खुश करने के लिए सिर्फ एक लोटा जल ही बहुत होता है और सोमवार का दिन महादेव की पूजा के लिए सर्वोत्तम दिन होता है। अगर आप प्रतिदिन मंदिर नहीं जा पाते हैं तो सिर्फ सोमवार के दिन महादेव की पूजा करके उन्हें प्रसन्न किया जा सकता है। एक लोटा जल और बेलपत्र के साथ अगर शिव जी के इन मंत्रों का जाप किया जाए तो शिव शंभु जल्द ही प्रसन्न होकर सभी के दुखों का अंत कर देते हैं। आइए जानते हैं आज का यह विशेष मंत्र। दोस्तों, वीडियो में आगे बढ़ने से पहले आप सभी से एक प्रार्थना करते हैं कि वीडियो को लाइक ज़रूर करिएगा और कमेंट बॉक्स में हर हर महादेव ज़रूर लिखिएगा। चैनल को भी सब्सक्राइब कर लीजिए और इस वीडियो को भी शेयर करना मत भूलिएगा। आइए इस महामंत्र को श्रवण करते हैं। ओम नमो भगवते रुद्राय नमः। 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 ॐ नमो भगवते रुद्राय नमः। ॐ नमो भगवते रुद्राय नमः। ॐ नमो भगवते रुद्राय नमः।